इत्थं दानवेन्द्रः हिरण्यकशिपुः परिगृह्य मानवैरः वैरानुबन्धजाज्वल्यमान रोषानल जङ्घखन्यमान विज्ञान विनय विनय गाम्भीर्य जेगीयमान हृदय हृदय चाञ्चल्यमान तामस तामस गुण चङ्क्रमाणस्थैर्यो भूत्वा विस्रम्भेण हुङ्कृत्य बालं प्रह्लादं परमभागवतं धिक्कृत्य भगवन्तं श्रियपतिम् अस्मिन् स्तम्भे दर्शयेति। कनकमय कङ्कण प्रेङ्कार शब्दपूर्वकं दिग्दन्ति दन्तभेदनपाटव प्रशस्तेन हस्तेन सभामण्डपस्तम्भे प्रताडिते प्रक्षुभित परिविदलित दश दिगन्ता तन्महास्तम्भात् बम्भज्यमानात् प्रोद्भूतैः जञ्जन्यमानैः प्रलयवेला सम्भूत सप्तस्कन्धबन्धुर समीरण सङ्घटित घोररजो घुष्यमान महाबलाहकवर्ग निर्गत निबिड निष्ठुर दुस्सह निर्घात सङ्घ निघोष निकाशच्छटच्छट स्फट स्फट ध्वनि प्रमुख भयङ्करारवपुञ्जैः परिव्याप्तैः निरवकाशम् आकाशकुहरान्तरालेषु परिपूरितेषु प्रक्षुभित प्रकम्पित स्वस्वस्थानतया परवशैः नितान्तदोधूयमान हृदयैः पितामह महेन्द्र वरुण वायुशिखिमुख चर चर जन्तुजालैः सह ब्रह्माण्ड कटाहेषु परिस्फोटितेषु भगवान् श्रियः पति श्रीमन्नारायण भक्तानामभयङ्कर दुष्ट निग्रह शिष्ट परिपालन क्षमः शरणागत वत्सलः प्रफुल्ल पद्मयुगल सङ्काश भास्वर चक्र चापहल कुलिश जल चर रेखाङ्कित चारु चरण तलः चरण चङ्क्रमण खन विनमित विश्व विश्वम्भरा भारधौरेय दिक्कुम्भि कुम्भिन सकुम्भिनीधर कूर्म कुलशेखरः जलराशि जात शुण्डाल शुण्डादण्ड मण्डित प्रकाण्ड प्रचण्ड महोरुस्तम्भयुगलः घणघणायमान मणिकिङ्किणी कणमुखरित मेखला वलय वलयित पीताम्बर परिशोभित कटिप्रदेश निर्जर निम्नगावृत्तवर्तुल कमलाकर गम्भीरनाभिविवरः कुलाचल सानुभाग सदृश कर्कश विशाल वक्षस्थल दुर्जन दनुज धैर्यलतिकाल वित्रायमान रक्षो राजवक्षो भाग विशङ्कटक्षेत्र विलेखन चन्दलाङ्गलायमान शरणागत नयन चकोर चन्द्ररेखायमान वज्रायुध प्रतिमान भासमान निशातन खरतर मुख नखर शङ्ख चक्र गदा खड्ग कुन्त तोमर प्रमुख नानायुधमहोत्तुङ्गमहीधर शृङ्गसन्निभः वीरसागर वेलायमान मालिका विराजमानः निरर्गलानेकशतभुजार्गलः मञ्जुमञ्जीरमणिपुञ्जरञ्जित मञ्जुलहार केयूर कङ्कण किरीट मकर कुण्डलादिभूषण भूषितः त्रिवलियुत शिखरि शिखराभ परिणद्ध बन्धुर कन्धरः प्रकम्पन कम्पित पारिजात पादप पल्लव प्रतीकाशकोपावेश सञ्चलिताधरः शरत्कालमेघजालमध्य धगद्धगायमान तटिलता समान देदीप्यमान दंष्ट्राङ्कुरः कल्पान्तकाल सकल भुवनग्रसन विलसन विजृम्भमान सप्त जिह्व जिह्वा तुलित तरलतरायमान विभ्राजमान जिह्वः मेरुमन्दर महागुहान्तराल विस्तार विपुल वक्त्र नासिकारन्ध्रः नासिकारन्ध्र निस्सरन् निबिड निश्वास निकर संघट्टन संक्षोभित सन्तप्यमान सप्त सागरः पूर्व पर्वत विद्योतमान खद्योत मण्डल सदृक्ष समञ्चित लोचनः लोचनाञ्चल समुत्कीर्यमान विलोल कीलाभील विस्फुलिङ्ग वितानरोरुध्यमान तारकाग्रह मण्डलः शक्रचाप सूचिरादभ्रमहाभ्रूलता बन्ध बन्धुर भयङ्कर वदनः घनतर गण्ड शैलतुल्य कमनीय गण्ड भागः सन्ध्यारागरक्तधाराधर मालिका प्रतिम महाभ्रङ्कशतन्ततन्यमान पटुतर सटाजाल सटाजाल सञ्चाल सञ्जात वाताहति डोलायमान वैमानिक विमानः निष्कम्पित शङ्खवर्णमहोर्ध्वकर्णः मन्धदण्डायमान मन्दर वसुन्धराधर परिभ्रमण वेग समुत्पद्यमान वियन्मण्डल मण्डित सुधाराशि कल्लोल सीकराकार भासुर केसरः पर्वाखर्व शिशिर किरणमयूख गौरतनूरुहः निजगर्जानिनद निर्दलित कुमुद सुप्रतीक वामनैरावण सार्वभौम प्रमुख दिगिभराज कर्णकोटरः धवलधराधर दीर्घ दुरवलोकनीय दिव्य देहः देह प्रभापटल निर्मथ्यमान परिपङ्क्तियातुधान निकुरुम्ब गर्वान्धकार प्रह्लाद हिरण्यकशिपुरञ्जन भञ्जन निमित्तान्तरङ्ग बहिरङ्ग जेगीयमान करुणावीररस संयुतः महाप्रभावः श्रीनारायण नरसिंहः नारायण वीरसिंहः नारायण क्रूरसिंहः नारायण दिव्यसिंहः नारायण व्याघ्रसिंहः नारायण व्याघ्रसिंहः नारायण पुच्छसिंहः नारायण पूर्णसिंहः नारायण रौद्रसिंहः भीषण भद्रसिंहः विह्वल नेत्रसिंहः बृंहित भूतसिंहः निर्मल चित्रसिंहः निर्जितकालसिंहः कल्पितकल्पसिंहः कामदकामसिंहः भुवनैकपूर्णसिंहः कालाग्निरुद्रसिंहः अनन्तसिंहराजसिंहः जयसिंहरूपसिंहः नरसिंहरूपसिंहः रणसिंहरूपसिंहः महासिंहरूपसिंहः अभयङ्कररूपसिंहः हिरण्यकशिपुहारिसिंहः प्रह्लादवरदसिंहः भक्ताभीष्टदायिसिंहः लक्ष्मीनृसिंहरूपसिंहः अत्यद्भुतरूपसिंहः श्रीनृसिंहदेव आत्मनः सकलभुवनव्याप्तिं निजभृत्य भाषितं च सत्यं विधातुं प्रपन्न रक्षणाय परिस्फोटित तन्महास्तं हे पर्यतृष्यत पर्यतृष्यत इति श्रीनृसिंहावतारचूर्णिका।